कल्याणवृष्टिभिरिवामृतपूरिताभिः। लक्ष्मी स्वयंवरणमङ्गलदीपिकाभिः। सेवाभिरम्ब तव पादसरोजमूले। नाकारि किं मनसि भाग्यवतां जनानाम्। एतावदेव जननी स्पृहणीयमास्ते। त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे। सान्निध्यमुद्यदरुणायुतसोदरस्य। त्वद्विग्रहस्य परया सुधया प्लुतस्य। ईशत्वनामकलुषा कति वा न सन्ति। ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः। एकः स एव जननी स्थिरसिद्धिरास्ते। यः पादयोस्तव सकृत्प्रणतिं करोति। लब्ध्वा सकृत् त्रिपुरसुन्दरि तावकीनं। कारुण्यकन्दलितकान्तिभरं कटाक्षं। कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः। सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि। ह्रींकारमेव तव नाम गृह्णन्ति वेदा। मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे। त्वत्संस्मृतौ यमभटाभिभवं विहाय। दीव्यन्ति नन्दनवने सह लोकपालैः। हन्तु पुरामदिगलं परिपीयमानः। क्रूरः कथं न भविता गरलस्य वेगः। नाश्वासनाय यदि मातरिदं तवार्धं। देवस्य शश्वदमृताप्लुत शीतलस्य। सर्वज्ञतां सदसि वाक्पटुतां प्रसूते। देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः। किं च स्फुरन्मुकुटमुज्ज्वलमातपत्रं। द्वे चामरे च महतीं वसुधां ददाति। कल्पद्रुमैरभिमतप्रतिपादनेषु। कारुण्यवारिधिभिरम्भभवत्कटाक्षैः। आलोकय त्रिपुरसुन्दरि मामनाथं। त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णम्। हन्तेतरेष्वपि मनांसि निधाय चान्ये। भक्तिं वहन्ति किल पामरदैवतेषु। त्वामेव देवि मनसा समनुस्मरामि। त्वामेव नौमि शरणं जननि त्वमेव। पक्षेषु सत्स्वपि कटाक्षनिरीक्षणानाम्। आलोकय त्रिपुरसुन्दरि मां कदाचित्। नूनं मया तु सदृशः करुणैकपात्रं। जातो जनिष्यति जनो न च जायते वा। ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाख्यां। किं नाम दुर्लभमिह त्रिपुराधिवासे। मालाकिरीटमदवारणमाननीया। तान् सेवते वसुमती स्वयमेव लक्ष्मीः। सम्पत्कराणि सकलेन्द्रियनन्दनानि। साम्राज्यदाननिरतानि सरोरुहाक्षी। त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिसङ्कलयन्तु नान्यम्। कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य कण्डपरशोः परभैरवस्य पाशाङ्कुशैक्षवसरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका। लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कशोणं भास्वत्किरीटममृतांशुकलावतंसं मध्ये त्रिकोणनिलयं परमामृतार्द्रम्। ओंकारमेव तव नाम तदेव रूपं त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादेः। ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणिभुजो भवन्ति वसगा लक्ष्मी चिरस्थायिनी। वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः। श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ कल्याणवृष्टिस्तवः सम्पूर्णः।